श्री सीतारामचंद्राभ्याम नमः। श्रीमद्वाल्मीकि रामायणं द्वात्रिंशः सर्गः। ब्रह्मयो निर्महानासीत् कुशो नाम महातपाः अक्लिष्टव्रतधर्मज्ञः सज्जन प्रतिपूजकः स महात्मा कुलीनायां युक्तायां सुमहाबलान् वैदर्भ्यां जनयामास चतुरः सदृशान् सुतान् कुशाम्बं कुशनाभं च असुरतरजसं वसुन् दीप्तियुक्तान् महोत्साहान् क्षत्रधर्मचिकीर्षया तानुवाच कुशः पुत्रान् धर्मिष्ठान् सत्यवादिनः क्रियतां पालनं पुत्रा धर्मं प्राप्स्यथ पुष्कलम्। कुशस्य वचनं श्रुत्वा चत्वारो लोकसत्तमाः निवेशं चक्रिरे सर्वे पुराणां नृवरास्तदा कुशाम्बस्तु महातेजाः कौशाम्बीम् अकरोत्पुरीम् कुशनाभस्तु धर्मात्मा पुरं चक्रे महोदयम् असुरतरजसो नाम धर्मारण्यं महामतिः चक्रे पुरवरं राजा वसुनाम गिरिव्रजम् एषा वसुमती नाम वसुस्तस्य महात्मनः एते शैलवराः पञ्च प्रकाशन्ते समन्ततः सुमागधी नदी रम्या मागधान् विश्रुता ययौ पञ्चानां शैलमुख्यानां मध्ये मालेव शोभते सैषा हि मागधी राम वसोस्तस्य महात्मनः पूर्वाभिचरिता राम सुक्षेत्रा सस्य मालिनी कुशनाभस्तु राजर्षिः कन्याशतमनुत्तमम् जनयामास धर्मात्मा घृताच्यां रघुनन्दन तास्तु यौवनशालिन्यो रूपवत्यः स्वलङ्कृताः उद्यानभूमिमागम्य प्रावृषीव शतहृदाः गायन्त्यो नृत्यमानाश्च वादयन्त्यस्तु राघव आमोदं परमं जगमुः वराभरणभूषिताः अथ ताश्चारु सर्वाङ्ग्यो रूपेणा प्रतिमा भुवि उद्यानभूमिमागम्य तारा इव घनान्तरे ताः सर्वा गुणसम्पन्ना रूपयौवनसंयुताः दृष्ट्वा सर्वात्मको वायुः इदं वचनमब्रवीत् अहं वः कामये सर्वा भार्या मम भविष्यथ मानुषस्त्यजतां भावो दीर्घमायुर्वाप्स्यथ चलं हि यौवनं नित्यं मानुषेषु विशेषतः अक्षयं यौवनं प्राप्ता अमर्यश्च भविष्यथ तस्य तद्वचनं श्रुत्वा वायोरक्लिष्टकर्मणः अपहास्य ततो वाक्यं कन्याशतमथाब्रवीत् अन्तश्चरसि भूतानां सर्वेषां सुरसत्तम
प्रभावज्ञाश्च ते सर्वाः किमर्थम् अवमन्यसे कुशनाभसुता देव समस्ताः सुरसत्तमा स्थानाच्चावयितुं देवं रक्षामस्तु तपो वयम् मा भूत्सकालो दुर्मेधः पितरं सत्यवादिनम् अवमन्य स्वधर्मेण स्वयं वरमुपास्महे पिता हि प्रभुरस्माकं दैवतं परमं च सः यस्य नो दास्यति पिता स नो भर्ता भविष्यति तासां तु वचनं श्रुत्वा हरिः परमकोपनः प्रविश्य सर्वगात्राणि बभञ्ज भगवान् प्रभुः अरत्नी मात्रा कृतयो भग्नगात्रा भयार्दिताः ताः कन्या वायुना भग्ना विविशुर्नृपतेर्गृहम् प्रविश्य च सुसम्भ्रान्ताः सलज्जाः शास्त्रलोचनाः स च तादयिता भग्नाः कन्याः परमशोभनाः दृष्ट्वा दीनास्तदा राजा सम्भ्रान्त इदमब्रवीत् किमिदं कथ्यतां पुत्र्यः को धर्मम् अवमन्यते कुब्जाः केन कृताः सर्वाः चेष्टन्त्यो नाभिभाषथ एवं राजा विनिश्वस्य समाधिं सन्दधे ततः। इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये बालकाण्डे 32 सर्गः।